सुब्रह्मण्यभुजङ्गम्। सदा बालरूपापि विघ्नाद्रिहन्त्री महादन्तिवक्त्रापि पञ्चास्यमान्या विधीन्द्रादिमृग्य गणेशाभिधामे विधत्तां श्रियं कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेकाषडास्या हृदि द्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम्। मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम्। यदा सन्निधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे य आस्ते तमीडे पवित्रं पराशक्तिपुत्रम्। यथाब्धेस्तरङ्ग लयं यान्ति तुङ्गाः तथैवापदः सन्निधौ सेवतां मे इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम्। गिरौ मन्निवासे नरायेधिरूढाः तदा पर्वते राजते तेधिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढः सदेवो मुदे मे सदा षण्मुखोऽस्तु। महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासा लसन्तं जनार्तिं हरन्तं श्रयामो गुहं तम्। लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम्। रणध्वंसके मञ्जुलेऽत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे। सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणि मेखला शोभमानां लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमानाम्। पुलिन्देशकन्याघना भोगतुङ्गस्तनालिङ्गनासक्त काश्मीररागं नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम्। विधौ क्लृप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते भषुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान्। सदा शारदा षण्मृगाङ्का यदि स्युः समुद्यन्त एव स्थिताश्चेत् समन्तात्। सदा पूर्णबिम्बाः कलङ्कैश्च हीनाः तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम्। स्फुरन्मन्दहासैः सहंसानि चञ्चत्कटाक्षावलीभृङ्ग सङ्घोज्ज्वलानि सुधास्यन्ति बिम्बाधराणीशसूनो तवालोकये षण्मुखाम्भोरुहाणि। विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्दिषु द्वादशस्वीक्षणेषु। मयीषत्कटाक्षः सकृत्पातितश्चेत् भवेत्ते दयाशील का नाम हानिः। सुताङ्गोद्भवो मेऽसि जीवेति षड्धा जपन्मन्त्रमेषो मुदा जिघ्रते यान् जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः। स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डल श्रीलसद्गण्डभागः कटोपीतवासाः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः। इहायाहि वत्सेति हस्तान् प्रसार्याह्वयत्यादराच्छङ्करे मातुरङ्कात् समुत्पत्यतातं शयन्तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिम्। कुमारेश सूनो गुहस्कन्द सेनापते शक्तिपाणे मयूराधिरूढ पुलिन्दात्मजाकान्त भक्तार्तिहारिन् प्रभो तारकारे सदा रक्ष मां त्वम्। प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कफोद्गारिवक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं द्रुतं मे दयालो भवाग्रे गुहत्वम्। कृतान्तस्य दूतेषु चण्डेषु कोपात् दहच्छिन्धि भिन्धीति मां तर्जयत्सु मयूरं समारुह्य माभैरिति त्वं पुरःशक्तिपाणिर्ममायाहि शीघ्रम्। प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारं न वक्तुं क्षमोऽहं तदानीं कृपाब्धेन कार्यान्तकाले मनागप्युपेक्षा। सहस्राण्डभोक्ता त्वया शूरनाम हतस्तारकः सिंहवक्त्रश्च दैत्यः ममान्तर्हृदिस्थं मनः क्लेशमेकं न हंसि प्रभो किं करोमि क्वयामि। अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लृप्तबाधं ममाधिं द्रुतं नाशयो मासु तत्त्वम्। अपस्मारकुष्ठक्षयार्षप्रमेह ज्वरोन्मादगुल्मादिरोगामहान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात् तारकारे द्रवन्ते। त्रिशिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः। मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने गुहादेवमन्यं न जाने न जाने। कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार। मृगाः पक्षिणो दंशकाये च दुष्टाः तथा व्याधयो बाधकाये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल। जनित्री पिता च स्वपुत्रापराधं सहेते न किं देवसेनाधिनाथ अहं चातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश। नमः केकिने शक्तये चापि तुभ्यं नमश्छागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु। जयानन्द भूमन् जयापारधामन् जयामोघकीर्ते जयानन्दमूर्ते जयानन्द सिन्धो जयाशेषबन्धो जय त्वं सदा मुक्तिदानेश सूनु। भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य स्वपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरः सः लभेत् स्कन्दसायुज्यमन्ते नरः सः।